अष्टपञ्चाशत् सर्गः। प्रहस्तवधः। ततः प्रहस्तं निर्यान्तं दृष्ट्वा भीमपराक्रमम् उवाच सस्मितं रामो विभीषणमरिन्दमः क एष सुमहाकायो बलेन महतावृतः आचक्ष्व मे महाबाहो वीर्यवन्तं निशाचरं राघवस्य वचः श्रुत्वा प्रत्युवाच विभीषणः एष सेनापतिस्तस्य प्रहस्तो नाम राक्षसः लङ्कायां राक्षसेन्द्रस्य त्रिभागबलसंवृतः वीर्यवानस्त्रविच्छूरः प्रख्यातश्च पराक्रमे ततः प्रहस्तं निर्यान्तं भीमं भीमपराक्रमं कर्जन्तं सुमहाकायं राक्षसैरभिसंवृतं तदर्श महती सेना वानराणां बलीयताम् अतिसञ्जातरोषाणां प्रहस्तमभिगर्जतां खड्गशक्यष्टिबाणाश्च शूलानि मुसलानि च गदाश्च परिगाः परासा विविधाश्च परश्वथाः धनुंषि च विचित्राणि राक्षसानां जयेषिणां प्रगृहीतान्यशोभन्त वानराणाभिधावतां जगृहुः पादपांश्चापि पुष्पितान् वानरषभाः शिलाश्च विपुला दीर्घायोद्धुकामाः प्लवङ्गमाः तेषामन्योन्यमासाद्य सङ्ग्रामः सुमहानभूत बहूनामश्मवृष्टिं च शर्वृष्टिं च वर्षितां बहवो राक्षसा युद्धे बहून् वानरयूथपान् वानरा राक्षसांश्चापि निजघ्नुर्बहवो बहून् शूलैः प्रमथिता केचित् केचिच्च परमायुधैः परिघैराहता केचित् केचिन्नाः परश्वथैः निरुच्छ्वासाः कथाः केचित् पतिता धरणीतले विभिन्नहृदया केचित् इषुसन्धानसन्धिताः केचिद्विधा कथाः खड्गैः स्फुरन्तः पतिता भुवि वानरा राक्षसैः शूलैः पार्श्वतश्च विविधारिताः वानरैश्चापि संक्रुद्धैः राक्षसौघाः समन्ततः पादपैर्गिरिशृङ्गैश्च सम्पिष्टा वसुधातले वज्रस्पर्शतलैर्हस्तैर्मुष्टिभिश्च हताभृशं वेमुः शोणितमास्येभ्यो विशीर्णदशनेक्षणाः आर्तस्वनं च स्वनतां सिंहनादं च नर्दतां बभूव तुमलः शब्दो हरीणां रक्षसायुधि वानरा राक्षसाः क्रुद्धा वीरमार्गमनुवृताः विवृत्तनयनाः क्रूराश्चक्रुः कर्माण्यभीतवत् नरान्तकः कुम्भहनुर्महनादः समुन्नतः एते प्रहस्तसचिवाः सर्वे जघ्नुर्वनौकसः तेषामापततां शीघ्रं निघ्नतां चापि वानरान् विविधो गिरिशृङ्गेण जघानैकं नरन्तकां दुर्मुखः पुनरुत्पाट्य कपिः स विपुलद्रुमं राक्षसं क्षिप्रमत्तस्थो समुन्नतमपोथयत् जाम्बवांस्तु संक्रुद्धः प्रगृह्य महतीं शिलां पातयामास तेजस्वी महानादस्य वक्षसि आतकुम्भहनुस्तत्र तारेणासाद्य वीर्यवान् वृक्षेणाभ्यतो मूर्ध्नि प्राणान् सन्त्याज्यद्रणे अमृष्यमाणस्तत्कर्म प्रहस्तो रथमास्थितः चकार कदनं धनुष्पाणिर्वनौकसाम् आवर्तैव संजज्ञे उभयोः सेनयोस्तदा क्षोभितस्य प्रमेयस्य सागरस्यैव निस्वनः महता हि शरोघेन प्रहस्तो युद्धकोविदः अर्दयामास संक्रुद्धो वानरान् परमाहवे वानराणां शरीरैश्च राक्षसानां च मेदिनी बभूव निचिता घोरा पतितैरिव पर्वतैः सामहि रुद्रौघेन प्रच्छन्ना सम्प्रकाशते सञ्छन्ना माधवे मासी पलाशैरिव पुष्पितैः हतवीरोघ वप्रान्तु बघ्ना युद्धमहाद्रुमां शोणितौघमहातोयां यमसागरगामिनीं यकृत्प्लीनमहापङ्कां विनिकीर्णात्र शैवलां भिन्नकायशिरोमीनामङ्गावयवशाद्वलां गृध्रहंसगणाकीर्णां कङ्कसारससेवितां मेधः फेनसमाकीर्णामार्तस्तनितनिस्वनां तां का पुरुषदुस्तारां युद्धभूमिमयीं नदीमिव घनापाये हंससारससेवितां राक्षसाः कविमुख्याश्च तेरुस्तां दुस्तरां नदीं यथा पद्मरजोध्वस्तां नलिनीं गजयूथपाः ततः सजन्तं बाणोघान् प्रहस्तं स्यन्दने स्थितं ततश्च तरसा नीलो विनिघ्नन्तं प्लवङ्गमान् उद्धूत इव वायुः खे महदभ्रबलं बलात् समीक्ष्याभिद्रुतं युद्धे प्रहस्तो वाहिनीपतिः रथेनादित्यवर्णेन नीलमेवाभिदुद्रुवे स धनुर्धन्विनां श्रेष्ठ विकृष्य परमाहवे नीलाय व्यसृजद्बाणान् प्रहस्तो वाहिनीपतिः ते प्राप्य विशिखानीलं विनिर्भित्य समाहिताः महीं जग्मुर्महावेगा ऋषिता इव पन्नगाः नीलः शरैरभिहतो निशीतैर्ज्वलनोपमैः सातं परमदुर्धर्षमापतन्तं महाकविः प्रहस्तं ताडयामास वृक्षमुत्पाट्य वीर्यवान् स तेनाभिहतक्रुद्धो नदन् राक्षसपुङ्गवः ववर्षशरवर्षाण प्लवगानां च मूपतौ तस्य बाणागणान् घोरान् राक्षसस्य महाबलः अपारयन् वारयितुं प्रत्यगृह्णन् निमीलितः यथैव गोवृषो वर्षं शारदं शीघ्रमागतम् एवमेव प्रहस्तस्य शरवर्षं दुरासदं निमीलिताक्षः सहसा नीलस्येः सुदारुणं रोषितः शरवर्षेण सालेन महता महान्
प्रजघानहयान्नीलः प्रहस्तस्य मनोजवान् ततः स चापमुद्गृह्य प्रहस्तैस्य महाबलः बभञ्ज तरसा नीलो ननाद च पुनः पुनः विधुनस्तु कृतस्तेन प्रहस्तो वाहिनीपतिः प्रागृह्यमसलं घोरं स्यन्दनादवपुप्लुवे तावुभौ वाहिनीमुख्यौ जातवैरोतरस्विनौ स्थितौ कृतजदिद्धाङ्गदौ प्रभिन्नाव्यवकुञ्जरौ उल्लिखन्तौ सुतीक्ष्णाभिर्दंष्ट्राभिरितरेतरं सिंहशार्दूलसदृशौ सिंहशार्दूलचेष्टितौ विक्रान्तविजयो वीरो समरेष्वविनर्तिनौ काङ्क्षमाणौ विषः प्राप्तुं वृत्रवासवयोः समौ अजघान तदा नीलं ललाटे मुसलेन सह प्रहस्तः परमायत्तस्तस्य शुस्रावशोणितं ततः शोणितदिग्धाङ्गः प्रगृह्य सुमहातरुं प्रहस्तस्योरसि क्रुद्धो विससर्ज महाकपिः तमचिन्त्य प्रहारं स प्रगृह्य मुसलं महत् अभिदुद्राव बलिनं बलान्नीलं प्लवङ्गमं तमुग्रवेगं संरब्धमापतन्तं महाकपिः ततः सम्प्रेक्ष्य चक्राः महावेगो महाशिलां तस्य युद्धाभिकामस्य मृद्धे मुसलयोधिनः प्रहस्तस्य शिलान्नीलो मूर्ध्नि तूर्णमपातयत् सा तेन कपिमुख्येन विमुक्ता महती शिला बिभेद बहुधा घोरा प्रहस्तस्य शिरस्तदा स गता सुर्गतश्रीको गतसत्त्वो गतेन्द्रियः पपात सहसा भूमौ छिन्नमूल इव द्रुमः प्रभिन्न शिरसस्तस्य बहु शुस्रावशोणितं शरीरादपि शुस्रावा गिरेः प्रस्रवणं यथा हते प्रहस्ते नीलेन तदकम्प्यं महद्बलं राक्षसामप्रहृष्टानां लङ्कामभिजगामः न शेकुः समरे स्थातुं निहते वाहिनीपतौ सेतुबन्धं समासाद्य विशीर्णं सलिलं यथा हते तस्मिंश्चमो मुख्ये राक्षसास्ते निरुद्यमाः रक्षः प्रतिगृहं गत्वा ध्यानमूकत्वमास्थिताः प्राप्ताशोकार्णवं तीव्रं निस्संज्ञा इव ते भवन् ततस्तु नीलोऽवधी महाबलः प्रशस्यमानः स्वकृतेन कर्मणा समेत्य रामेण स्वलक्ष्मणेन च प्रहट्टरूपस्तु बभूव यूतपः इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां युद्धकाण्डे प्रहस्तवधो नाम 58 सर्गः। जानकीकान्तस्मरणं जय जय राम राम।